विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु
त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः
विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु
त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः
विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का
का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु
त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः।
विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु
त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः।
विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का
का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्ब यैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु
त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः। विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु। त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः।
विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु
त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरा परोक्तिः।